ऋणमोचन मंगल स्तोत्रम। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताक्षश्च सामागानां कृपाकरः धरात्मजः कूजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यश्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रं कारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशयः ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुरारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शुक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महन्तीं श्रियमाप्नोति यः परो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तं ऋणमोचन मंगलस्तोत्रं सम्पूर्णम्।